नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच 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 इमं विवस्वते योगम् इमं विवस्वते योगम् प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगप्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते
ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् तांस्तथैव भजाम्यहम् तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिम् काङ्क्षन्तः कर्मणां सिद्धिम् काङ्क्षन्तः कर्मणां सिद्धिम् यजन्त इह देवताः यजन्त इह देवताः यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके क्षिप्रम् हि मानुषे लोके क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा सिद्धिर्भवति कर्मजा सिद्धिर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् चातुर्वर्ण्यं मया सृष्टम् चातुर्वर्ण्यं मया सृष्टम् गुणकर्म विभागशः गुणकर्म विभागशः गुणकर्म विभागशः तस्य कर्तारमपि माम् तस्य कर्तारमपि माम् तस्य कर्तारमपि माम् विद्य कर्तारमव्ययम् विद्य कर्तारमव्ययम् विद्य कर्तारमव्ययम् न माम् कर्माणि लिम्पन्ति न माम् कर्माणि लिम्पन्ति न माम् कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा न मे कर्मफले स्पृहा न मे कर्मफले स्पृहा इति माम् योऽभिजानाति इति माम् योऽभिजानाति इति माम् योऽभिजानाति कर्मभिर्न स बध्यते कर्मभिर्न स बध्यते कर्मभिर्न स बध्यते किम् कर्म किमकर्मेति किं कर्म किमकर्मेति किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् यज्ञात्वा मोक्षसे शुभात् यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यम् कर्मणो ह्यपि बोधव्यम् कर्मणो ह्यपि बोधव्यम् बोद्धव्यम् च विकर्मणः बोधव्यम् च विकर्मणः बोधव्यम् च विकर्मणः अकर्मणश्च बोद्धव्यम् अकर्मणश्च बोधव्यम् अकर्मणश्च बोधव्यम् गहना कर्मणो गतिः गहना कर्मणो गतिः गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् कर्मण्यकर्म यः पश्येत् कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः अकर्मणि च कर्म यः अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सबुद्धिमान् मनुष्येषु सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्न कर्म कृत् संयुक्तः कृष्ण कर्म कृत् संयुक्तः कृष्ण कर्म कृत् यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः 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 ज्ञानाग्निदग्धकर्माणम् ज्ञानानिदग्धकर्माणम् ज्ञानानिदग्धकर्माणम् तमाहुः पण्डितम् बुधाः तमाहुः पण्डितम् बुधाः तमाहुः पण्डितम् बुधाः त्यक्त्वा कर्मफलासङ्गम् त्यक्त्वा कर्मफलासङ्गम् त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः नित्यतृप्तो निराश्रयः नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि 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 नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा त्यक्तः सर्वपरिग्रहः त्यक्तः सर्वपरिग्रहः त्यक्तः सर्वपरिग्रहः शारीरं केवलं कर्म शारीरं केवलं कर्म शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे